दयाकर सभापते तव तु बिल्वपत्रादिभिः समर्च्य पदपङ्कजम् सुलभमेव कैवल्यदम् कदाहमभवम् धियो विषयलम्पटोऽज्ञः कथम् चिदम्बरमहानटम् हृदि विचिन्तये सन्ततम् न चास्मि कुशलस्मृतौ स्मृतिपुराणकाव्येषु वा कलासु विविधासु वा परिचितोऽस्म्यहम् नैव भोः कथम् नु मयि भूभुजाम् भवतु हर्षपूरस्वतः चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् नटेश सुरपूजितम् तव तु कुञ्चिताङ्घ्रिम् जनाः विचिन्त्य सकलेप्सितम् समुपयन्ति भक्ता न किम् कथम् नु विषयोन्मुखः शिवकपर्दिनम् सन्ततम् चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् सदा शिव भवाम् स्मृतः क्षणिकतोऽपि सर्वार्तिः विना समयदेशकालः भाग्यहीनस्त्वयम् त्वदीय परिचिन्तन रहित नष्टजन्मा सदा चिदम्बरमहानटम् हृदि विचिन्तये त्वामहम् त्वमेव जनको मम त्वमसि मे प्रसूरुन्मनाः त्वमेव सुहृदुत्तमः त्वमसि सूनुरादादयः भवन्तमगजाधिप त्रिदश सार्वभौमत्वकम् चिदम्बरमहानटम् हृदि विचिन्तये सन्ततम्।